ये फिनिश चलो चलो रखो तो उसका ना न्याय चर्चेयमीशस्य मनन व्यपदेश भाग उपासनैव क्रियते श्रवणानन्तरागता। अहमस्मि झौपाहवो महेशः भुवनेश्वरतः शास्त्रालोचनात्मक कार्यक्रमे भवतां भवतीनां सर्वेषां सर्वासाञ्च स्वागतम्। अद्य चर्चायाः विषयः निर्धारितः अस्ति न्यायशास्त्रस्य स्वरूपं लक्ष्यं च इति। शास्त्र संरक्षणं लोकोपकारकम् इति तु विदुषां विदितमेव। अनभ्यासे विषं शास्त्रम् इत्यपि सुप्रसिद्धम्। सिद्धांत कौमुद्यां कृच्छ गहनयोः कषः इति सूत्रे भट्टोजि दीक्षितः उदाहरणं प्रादात् कष्टं शास्त्रमिति। परम् अभ्यासवतां शास्त्रं शारद कौमुदी विहारवदेव भवति। भारतीय परंपरायां शास्त्रचिन्तनस्य महती सुदीर्घा सुप्रतिष्ठिता च परंपरा विद्यते। सा परंपरा अद्यापि जीविता जागृता चास्ति विदुषां सत्प्रयासेन ईश्वरानुग्रहेण च। परमकारुणिकैः महर्षिभिः प्रवर्तितानां श्रुतिसारप्रसारपराणां शास्त्राणां विपुलवैकास्यं तद ऐहिक पारमार्थिक लक्ष्यावाप्त्युद्दिष्टं सत् अद्यावधि प्रवर्तते। मन्ये एतल्लक्ष्यं सम्पोषयितुं शास्त्राणां संप्रवर्तनाय संवर्धनाय संरक्षणाय एव एतादृश इंटरनेट फेसबुक माध्यमेन कार्यक्रमः आयोजकैः विद्वद्भिः आयोजितः। अवसरेऽस्मिन् तेभ्यः आयोजकेभ्यः कार्यक्रममुख्येभ्यः सक्रिय सदस्येभ्यः वक्तृ विद्वद्मण्डलेभ्यः श्रोतृ संस्कृतानुरागिजनेभ्यश्च यथायथं प्रणतिपुरस्सरं हार्दान् धन्यवादान् साधुवादांश विज्ञाप्य न्यायशास्त्रस्य स्वरूपं लक्ष्यं च इति विषयमधिकृत्य चर्चा प्रारभ्यते। चर्चाक्रमे न्यायशास्त्रस्य कथम अध्यात्म विद्यात्वम्, अस्य शास्त्रस्य कथम लौकिक विद्यात्वम्, कथम अस्य न्याय शास्त्रस्य सर्वशास्त्रोपकारकत्वम्, लोकोपयोगित्वम्, सामाजिकोपयोगित्वम्, कथम च अनादित्वम्। नव्य न्याय प्राचीन न्यायोर्मध्ये को भेदः? प्राचीन न्याय सत्वे नव्य न्यायाविर्भाव प्रयोजनं किम्? अस्य शास्त्रस्य मुख्यं प्रयोजनं लक्ष्यं किम् इत्यादि विषये चर्चा भविष्यति। जानन्त्येव भवन्तः यत् अस्माकं भारतीयानां कृते चतुर्विध पुरुषार्थ संपत्तिरेव जीवन सार्थक्यं लक्ष्यं च।
ते च पुरुषार्थाः धर्मार्थ काम मोक्षात्मकाः। तत्र आद्यत्रयम् वर्तमान जीवन संबद्धम मोक्षस्य परम पुरुषार्थः। वेदोपजीविनां दर्शनानां मुख्यं लक्ष्यं भवति आत्मतत्व विस्फोरण पूर्वक निःश्रेयस साधनमेव। बृहदारण्यके मैत्रेयी ब्राह्मणे याज्ञवल्क्येन उक्तम् आत्मावारे द्रष्टव्यः श्रोतव्यो मंतव्यो निदिध्यासितव्यः। मैत्रेयी आत्मनो वारे दर्शनेन श्रवणेन मत्या विज्ञानेन इदं सर्वं विदितं भवति। नूनं भारतीयानाम् अस्माकं कृते अयं भवति सारतमोपदेशः। संसारेऽस्मिन् सर्वेषां प्राणिनां सुखप्राप्तये दुःखनिवृत्तये च निसर्गत एव जायमाना प्रवृत्तिः दृश्यते। तत्रापि यादृशं सुखं प्राप्तुं यः प्रयतते स एव तं सुखम् अवाप्य ततोप्यधिकं सुखं प्राप्तुं प्रवर्तते, न कोऽपि तस्मात् विरमति। प्राणिनाम् अयं स्वभावः यत्ते प्राप्त सुखापेक्षया अधिकं सुखम् अभिलषन्ते, प्राप्त दुःख निवृत्त्यपेक्षया अधिका दुःख निवृत्तिः अभिलषन्ते। दुःख पंक निमग्न प्रपंचे अनादिकालादेव नैरन्तर्येण सुख प्राप्तु कामनया जीवाः प्रयतमानाः सन्ति। न केऽपि जीवाः दुःखम् इच्छन्ति, परन्तु भौतिक जीवने क्षणिक सुखेन सह अनवरत रूपेण दुःखं प्राप्नुमो वयम्। तत्र स्पष्टम् इदं कारणं यत् वयं यं पदार्थं सुखम् अनुमिनुमः वस्तुतः स सुखाभासः दुःखमेव तत्। अस्मात् दुःखात् विनिर्मुक्तये शास्त्रकाराः दार्शनिकाः वैज्ञानिकाः विविध विचक्षणाः मनीषिणः कृतप्रयत्नाः प्रयत्नशीलाश्च दृश्यन्ते। क्रमेऽस्मिन् केचन मंत्रतंत्र विधानं मन्वानाः, केचन औषधिं स्वीकुर्वाणाः, केचन आत्मतत्व साक्षात्कारं मण्डयमानाः दृश्यन्ते। इत्थम् अनादिकालादारभ्य विचारोऽयं प्रवृत्तः यत् आत्यन्तिक दुःख निवृत्तिः सुख प्राप्तिर्वा कथम् अवाप्नुयादिति। तदर्थं मार्गान् अन्विच्छन्तः ऋषयः स्वस्वमतानुसारं विभिन्नान् पथः प्रदर्शयामासुः। फलतः भारतीय वैज्ञानिक मंडले न्याय वैशेषिक सांख्य योग पूर्व मीमांसा उत्तर मीमांसा बौद्ध जैन चार्वाक प्रभृतीनि दर्शनानि आविर्बभूवुः। वस्तुतः मानवाः यदि सुखं वाञ्छन्ति तर्हि सर्वप्रथमं पदार्थ तत्वानां परिज्ञानं नितराम् अपेक्षितम्। पदार्थ तत्व ज्ञानानन्तरमेव सांसारिक व्यवहाराणां कर्तव्य बोध पुरस्सरं सम्यक् परिपालनं कृत्वा सर्वान्ते परम पुरुषार्थभूतं मोक्षं जनाः प्राप्नुयुः। यल्लक्ष्यं
न केवलं नैयायिकानाम् अपितु प्रायः सर्वेषां भारतीय दार्शनिकानां विद्यते। अस्तु, इत्थम् अनेक विधम् अर्थम् अर्थयमानानां मानवानां हित साधनैक व्रतिनः महर्षयः नानाविधान् मोक्षोपायान् प्रदर्शयितु कामाः विविध शास्त्राणि निरमाशिषुः। तानि च न्याय भाष्यकृता वात्स्यायनेन अर्थशास्त्रकृता कौटल्येन च विद्योद्देश प्रकरणे आन्वीक्षिकी त्रयी वार्ता दंड नीतिश्च शाश्वतीति भाग चतुष्टये प्रविभक्तानि। तत्र आन्वीक्षिकी न्यायशास्त्रम्, त्रयी श्रौतार्थ निरूपणपणानि मीमांसादि शास्त्राणि, वार्ता कृषि वाणिज्यादि धनागमोपाय प्रतिपादकानि शास्त्राणि, दंडनीतिश्च राष्ट्र व्यवस्था प्रतिपादकं राजनीति शास्त्रम्। तत्र प्रथमतया निर्दिष्टम् आन्वीक्षिकी शास्त्रम् परमकारुणिकेन महामुनिना गौतमेन तापत्रय पराहतानां जीवानां सर्वविध दुःखोपशान्तये प्रवर्तितम्। आत्मादि तत्व प्रतिपादकत्वात् यथा न्याय दर्शनमिदम् अध्यात्म विद्या तथैव लौकिक विद्यापि संशय प्रयोजनादीनां तत्त्ववित्पादकत्वात्। प्रमाणं न्यायो मीमांसा धर्मशास्त्राणीति श्रुत्या त्रैविद्येभ्यस्त्रयीं विद्यां दण्डनीतिं च शाश्वतीं आन्वीक्षिकीं चात्मविद्यां वार्तारम्भांशलोकतः इत्यादि स्मृत्या अंगानि वेदाश्चत्वारो मीमांसा न्यायविस्तरः धर्मशास्त्रं पुराणं च विद्या हीयताश्चतुर्दश आयुर्वेदो धनुर्वेदो गान्धर्वश्चेति ते त्रयः अर्थशास्त्रं चतुर्थं च विद्या ह्यष्टादशैव ताः इत्यादि पौराणिक वचनेन च न्यायशास्त्रस्य यथा अध्यात्म विद्यात्वं प्रतिपादितं भवति तथैव सुप्राचीनत्वमपि। न्यायशास्त्रस्य विविध नामान्तराणि अपि सुप्रसिद्धानि सन्ति। आन्वीक्षिकी विद्या, न्याय विद्या, न्यायशास्त्रं, प्रमाणशास्त्रं, तर्कशास्त्रं, हेतुशास्त्रं, योगः, वाको वाक्यम् इत्यादि नामान्तराणि सुप्रसिद्धानि सन्ति। आन्वीक्षिकी शब्दस्य व्युत्पत्तिः न्याय भाष्यकृद्भिः इत्थं कृता दृश्यते। प्रत्यक्षागमाश्रितं प्रत्यक्षागमाभ्याम ईक्षितस्य अन्वीक्षणम् अन्वीक्षा तया प्रवर्तत इत्यान्वीक्षिकी न्याय विद्या न्याय शास्त्रमिति। प्रत्यक्षागमाश्रितम् इत्यस्य प्रत्यक्षागमा विरोधीत्यर्थः। तेन आर्षं धर्मोपदेशं च वेदशास्त्राविरोधिना यस्तर्केणानुसन्धत्ते स धर्मं वेद नेतरः इति मनुस्मृतौ तर्कपदेन अनुमानात्मिका अन्वीक्षा विवक्षिता इति भाष्यकारः अभिप्रैति।
एतेन अनुमान व्युत्पादकं शास्त्रम् आन्वीक्षिकी इत्युक्तं भवति। योगात्मक दृष्ट्या केचन न्यायपदम् इत्थं व्याख्यान्ति। नीयन्ते प्राप्यन्ते विवक्षिताः अर्थाः सिद्धिं प्रतियेन असौ न्याय इति। भाष्यकाराः अपि यौगिक रूढ़ि विचारेण विवृण्वन्तः न्यायपदं प्रमाणैः अर्थ परीक्षणं न्यायः इति रीत्या स्फोरयन्ति। प्रत्यक्षादि प्रमाण मूलाः प्रतिज्ञादयः पंचावयवाः प्रमाणानि तैः अर्थस्य परीक्षणं परीक्षा इति तात्पर्य टीकाकारः। पंचरूप चतुरूपो वा हेतुर्न्यायः प्रतिज्ञाद्यवयव समूहो वा न्यायः इत्यपि टीका दृश्यते। इत्थं पंचावयवात्मक न्याय व्युत्पादकत्वात् अस्य शास्त्रस्य न्याय विस्तरः इत्यपि व्यपदेशो विद्यते। एतावता परार्थानुमानं न्यायः इति प्रतिपादितं भवति। परार्थानुमानवत् प्रतिज्ञादि पंचक समुदायोपि न्याय शब्देन व्यपदिश्यते। अयं न्यायः प्रत्यक्षादि प्रमाण मूलकतया परमन्यायत्वेन व्यपदिष्टः भाष्यकारेण। न्यायशास्त्रस्य पक्ष प्रतिपक्ष भावेन विचार प्रधानतया परार्थानुमानस्य प्राधान्यात् परार्थानुमानस्य च न्यायसाध्यत्वात् न्यायप्रधानमिदं शास्त्रम् इति गौतमीय शास्त्रस्य न्यायशास्त्रम् इति विशेष संज्ञा विद्यते। समस्त प्रमाण व्यापारादर्थाधिगतिर्न्यायः इत्याह वार्तिककारः उद्योतकरः। आगमः प्रतिज्ञा, हेतुः अनुमानम्, उदाहरणं प्रत्यक्षम्, उपमानम् उपनयः इत्येवं न्याये सर्वेषां प्रमाणानां प्रवृत्तिः अस्तीति प्रमाण चतुष्टय व्युत्पादकत्वात् अस्य न्यायशास्त्रस्य प्रमाणशास्त्रम् इत्यपि संज्ञा विद्यते। योऽवमन्येत ते मूले हेतुशास्त्राश्रयाद्विजः इति मनुस्मृतितः अस्य शास्त्रस्य हेतुशास्त्रम् इत्यपि संज्ञा आसीत् इत्यवगम्यते। प्रमाण प्रदर्शिते विषये युक्तायुक्त विचार एव तर्क इत्युच्यते। अयं तर्कः प्रमा साधकानां प्रमाणानाम् अनुग्राहकः अतएव इति कर्तव्यता भवति तर्कः। तथा च तर्कव्युत्पादकत्वात् अस्य न्यायशास्त्रस्य तर्कशास्त्रम् इति व्यपदेशो विद्यते। किंच प्रतितंत्र सिद्धांत लक्षण सूत्र भाष्ये पुरुष कर्मादि निमित्तो भूत सर्गः योगानाम इत्युक्तत्वात् अस्य शास्त्रस्य योगः इत्यपि व्यपदेशो विद्यते। एवमेव सनत कुमार पृष्ठेन नारदेन उक्तम् ऋग्वेदं भगवोद्धेमि यजुर्वेदं सामवेदमाथर्वणं चतुर्थम् इतिहास पुराणं पंचमं वेदानां वेदं पितृं राशिं दैवं निधिं वाको वाक्यम्
इति भवति छान्दोग्योपनिषद वाक्यम। अनेन अस्य न्यायशास्त्रस्य न केवलं वाको वाक्यम इति संज्ञा लभ्यते अपितु अस्य न्यायशास्त्रस्य अनादित्वम अपि सिद्धं भवति। न्यायशास्त्रस्य प्रमाणमीमांसा, तत्त्वमीमांसा, ज्ञानमीमांसा च सारल्येन स्वस्व अभिप्राय प्रकटनार्थं सकल शास्त्रकारैः लोकैश्च समाद्रियन्ते। न्यायशास्त्रं समस्त शंका निवर्तकतया आगमादि रक्षणार्थं सुतराम् उपयुज्यते इति हेतोः कर्तव्यतया निर्णये आपतिते पंचविधान हेत्वा भाषान् सत्परामर्श सिद्धान् सर्वम् अभिलक्ष्य न्याय विद्या निबंध कृद्भिः सर्वत्र समादृता दृश्यते। अतएव भाष्यकारस्य वात्स्यायनस्य प्रदीपः सर्वविद्यानाम् उपायः सर्वकर्मणाम् आश्रयः सर्वधर्माणां विद्योद्देशे प्रकीर्तिता। किंच अर्थशास्त्रकारस्य कौटल्यस्य अपि प्रदीपः सर्वविद्यानाम् उपायः सर्वकर्मणाम् आश्रयः सर्वधर्माणां शश्वदान्वीक्षिकी मता इत्युक्तिः सर्वथा समीचीनैव प्रतिभाति। अनया च सर्वविद्या श्रेष्ठत्वम् अस्याः न्यायविद्यायाः प्रतिपादितं भवति। शास्त्रेषु चतुर्दश विद्यास्थानानि अपि प्रतिपादितानि सन्ति। यथा पुराण तर्क मीमांसा धर्मशास्त्रांग मिश्रिताः वेदाः स्थानानि विद्यानां धर्मस्य च चतुर्दश इति। एतेषु विद्यास्थानेषु आन्वीक्षिकी अपरपर्यायस्य न्यायस्य सर्वोपरि वैशिष्ट्यं विद्यते। विद्यास्थानं शब्दस्य अर्थस्तु वेदनं विद्या, तच्च नहि घटादि वेदनम् अपितु पुरुषार्थ साधन वेदनम्। एवञ्च पुरुषार्थ साधन परिज्ञानोपायत्वं विद्यास्थानत्वम् इति लभ्यते। एवञ्च सर्वेषु विद्यास्थानेषु वेद प्रामाण्य प्रतिपादकत्वात् न्यायशास्त्रस्य महत्त्वम् अधिकं विद्यते। अतएव न्यायमञ्जर्यां जरन्नैयायिकैः जयन्तभट्टैः उक्तं न्यायविस्तरस्तु मूलस्तम्भभूतः सर्वविद्यानां वेद प्रामाण्य रक्षा हेतुत्वात् इति। न्यायशास्त्रमिदं कथं सर्वविद्यानां प्रदीपभूतम् इति प्रश्ने सति समाधानत्वेन उच्यते न्यायशास्त्रोपवर्णित प्रमाणानि उपजीव्यैव इतरासां विद्यानां प्रवर्तमानत्वात् प्रदीपः। किंच द्रव्यगुणकर्मणाम् अभिमत अनभिमतोपायता परिज्ञानात् प्रदीपः। विद्या व्युत्पाद्यानां विषयाणां विधेयतया विशेष्यतया वा उपकारीति उपायः सर्वकर्मणां विद्यया प्रवर्तनायां कर्तव्यायां सहकारित्वात् सर्वधर्माणाम् आश्रयः।
इत्थम न्याय विद्येयम लोकस्योपकरोति व्यसने अभ्युदये च बुद्धिम अवस्थापयति प्रज्ञा वाक्य क्रिया वैशारद्यम च करोति तदुक्तम कामंदकीय नीति सारे आन्वीक्षिक्यात्म विद्या स्यात् ईक्षणात् सुख दुःखयोः इच्छमाणस्तया तत्वं हर्ष शोकौ विदस्यति इति तथा च व्यसने अभ्युदये च मनसः एक रूपतया अवस्थापनम प्रज्ञा वाक्य क्रिया वैशारद्यम च आन्वीक्षिक्याः व्यावहारिकं फलम प्रज्ञा वैशारद्यम आन्वीक्षिक्याः कथं व्यावहारिकं फलम इत्युक्ते मतयो यत्र गच्छन्ति तत्र गच्छन्ति वानराः शास्त्राणि यत्र गच्छन्ति तत्र गच्छन्ति ते नराः इति पद्येन स्फुटं समाधानम् अभिहितम् आचार्यैः। मित्राणि, न्यायशास्त्रस्य सर्वेषु शास्त्रेषु प्रवेशार्थम् अपेक्षा विद्यते। न केवलं दर्शनशास्त्रेषु प्रवेशार्थं न्यायशास्त्रस्य परिज्ञानम् अपेक्षितम् अपितु शास्त्रान्तरेषु व्याकरणादि शास्त्रेषु विप्रवेशाय न्यायशास्त्रस्य परिज्ञानं नितान्तम् आवश्यकं भवति। यथा वेदाः भारतीय संस्कृतेः सभ्यतायाः संस्कृत भाषायाश्च आधारभूतस्तम्भाः विराजन्ते तथैव वेद प्रामाण्य रक्षणार्थं न्यायशास्त्रमपि आधारभूतत्वेन शोभते तमाम्। प्रसिद्धस्य कश्चित् आभाणको विद्यते काणादं पाणिनीयं च सर्वशास्त्रोपकारकम् इति। सुक्ति घटक काणाद पदम न्यायशास्त्रस्यापि उपलक्षकम्। तत्र प्रथमत्वेन काणादस्यैव निर्देशे विशिष्ट वैलक्षण्यं प्रतीयते। वैलक्षण्यविदं न्यायशास्त्राध्ययनेन बुद्धिनैर्मल्यं त्वरित सूक्ष्म पदार्थ ग्रहण पाटवमिति। यतोहि सत्यामेव बुद्धि निर्मलायां निखिल शास्त्रेषु अध्ययनार्थं जनानां प्रवृत्ति संभवात्। अतएव सर्वैः न्यायशास्त्राध्ययनं कर्तव्यमेव। कणादेन प्रवर्तितं वैशेषिक दर्शनमपि न्याय दर्शनमेव। न्यायेनैव तस्यापि चरितार्थत्वात्। अतएव न्याय वैशेषिक दर्शनयोः समानतन्त्रत्वेन व्यपदेशः न्याय भाष्यादौ विद्यते। वस्तुतः पदार्थानां यथार्थ तत्वान्वेषणाय एव न्यायशास्त्रस्य प्रादुर्भावः। यथार्थ तत्वान्वेषणमेव सर्वेषां दर्शनानां लक्ष्यं। तदर्थं न्यायशास्त्रं सुदृढम् आधारं विधिं साधनानि च पुरस्करोति। सर्वेषां जीवानां सर्वविध कल्याणार्थं आकीट पतंगानां निःश्रेयस संपादनार्थं परम कारुणिकैः महर्षिभिः न्यायशास्त्रं प्रवर्तितम्। अतएव उक्तं प्रामाण्यवादारंभे अथ जगदेव दुःख पंक निमग्न मुद्दिधीर सुरष्टादश विद्यास्थानेष्वभ्यरहित तमाम आन्वीक्षिकीं परम कारुणिको मुनिः प्रणिनाय इति। महर्षिणा गौतमेन
प्रमाण प्रमेय संशय प्रयोजन दृष्टांत सिद्धांत अवयव तर्क निर्णय वाद जल्प वितंडा हित्वा भासच्छल जाति निग्रह स्थानानां तत्वज्ञानात् निश्रेयस प्राप्ति भविता भवतीति प्रतिपादिता। पदार्थानां यथार्थत्वेन परिज्ञाने जाते सांसारिक बंधन कारणी भूतस्य अप्रमेय विषयक भ्रमात्मक मिथ्या ज्ञानस्य निवृत्तिः जायते। न्याय शास्त्र परिज्ञानेन पांच भौतिकेस्मिन् शरीरे यत् आत्मत्व ज्ञानम नाम शरीरे इदं शरीरम आत्मा शरीर एव आत्मा इत्याकारकं यत् ज्ञानं विद्यते तस्य निवृत्तिः जायते। शरीर विषयकाः ये रागद्वेषादयः हानोपादानात्मक बुद्धि कारणीभूताः ते निवर्तन्ते। दोष निवृत्तौ च प्रवृत्तेः अपायो जायते अभावः जायते। प्रवृत्तेः अभावे सति तन्मूलक जन्माद्य भावः जन्माद्य भावे च एकविंशति दुःख ध्वंसः जायते। वस्तुतः दुःख कारणं जन्मादिरेव एवंच कारणीभूतस्य जन्मादेः अभावे सति कार्यभूतस्य दुःखस्य सुतराम एव अभावः जायते। अतएव उक्तं सूत्रकृता दुःख जन्म प्रवृत्ति दोष मिथ्या ज्ञानानाम उत्तरोत्तरापाये तदनन्तरापायादपवर्गः इति। न्याय दर्शनस्य द्वितीयस्मिन् सूत्रे महर्षिणा तत्त्वज्ञानस्य मिथ्या ज्ञान निवृत्ति द्वारा निःश्रेयस प्रयोजकता प्रतिपादिता। तच्च निःश्रेयसम् एकविंशति दुःख ध्वंस रूपम्। एकविंशति दुःखञ्च षडीन्द्रियाणि षड् विषयाः षड् ज्ञानं शरीरं सुखं दुःखं चेति। परंतु यावत्काल पर्यन्तं पदार्थेषु तेषां याथार्थ्यं न गृह्यते तावत्काल पर्यन्तं ततो भीतिरेव भवति। यतो हि मिथ्या ज्ञानम् आत्मनः आरभ्य प्रमेयेषु अपवर्ग पर्यन्तेषु अनेक विधं भवति। यथा अनात्मनि शरीरेन्द्रियादिषु आत्मत्व ज्ञानम् दुःखे सुखम इत्याकारकं मिथ्या ज्ञानम् अनित्ये जगति नित्यम इति ज्ञानम् अत्राणे त्राणमिति ज्ञानम् सभये निर्भयम् इति ज्ञानम् निर्भये सभयम् इति ज्ञानम् त्याज्येत पदार्थे अत्याज्यम् इति ज्ञानम् एवं विविध मिथ्या ज्ञानात् अनुकूल विषयेषु रागः प्रतिकूल विषयेषु च द्वेषः जायते। दोषेण रागद्वेषाच्च असत्य ईर्ष्या लोभ मोहादयो दोषाः जायन्ते। दोषैः संयुक्तः पुरुषः हिंसादि परदार परद्रव्य कामनादिषु प्रवर्तते। इत्थं प्रवर्तमानः पुरुषः सांसारिक बन्धनेन बद्धः सन् दुःख पंक निमग्नः भवति। अनात्मभूतेषु
शरीरेन्द्रियादिषु आत्मत्वमवगाहमानः सर्वदैव दुःखितो भवति। किंतु न्याय शास्त्रजन्य तत्त्वज्ञानानन्तरं पदार्थज्ञानानन्तरं अतद्भूतेषु पदार्थेषु या तत्वरूपा भ्रमात्मिका मिथ्या ज्ञान रूपा प्रतीतिः सा निवर्तते। तन्निवृत्तौ च दोषाणां निवृत्तिः भवति। दोषनिवृत्तौ च प्रवृत्तेः अपायो जायते। प्रवृत्त्यपाये च जन्मापायः। जन्मापाये च एकविंशति दुःखध्वंसः जायते। ततश्च आत्यन्तिक ऐकान्तिक दुःख निवृत्तिः। एतादृश आत्यन्तिक ऐकान्तिक दुःख निवृत्तिरेव न्यायाभिमत मोक्ष पदार्थः। अतएव उक्तं सूत्रकृता तदोत्यंत विमोक्षोपवर्गः इति। अत्र प्रश्नः जागर्ति। एतेषां सांसारिक दुःखानां यदि लौकिकोपायात् ध्वंस संभवः तर्हि कथं न्यायशास्त्राध्ययनं कुर्यात्? यतोहि शास्त्राध्ययने बहु कष्टं भवति। पूर्वमेव मया उक्तम् उदाहृतं कष्टं शास्त्रमिति। परन्तु अत्र उच्यते यद्यपि संसारावस्थायां तत्रत्य साधनैः लौकिकोपायैः दुःखध्वंसः जायते, किन्तु स दुःखध्वंसः आत्यन्तिको न भवति, अत्यन्ततः न भवति। पुनः तादृश दुःखानाम् उत्पत्ति न भवति इति निश्चयः न भवति। अतः तत्त्वज्ञानातिरिक्त साधनेन जायमाना या दुःख निवृत्ति सा आत्यंतिकी ऐकांतिकी न भवति। अतएव आत्यंतिक ऐकांतिक दुःख निवृत्त्यर्थम न्याय शास्त्र जन्य पदार्थ तत्वज्ञानम नितराम अपेक्षितम्। अस्तु। प्रमेय सिद्धि प्रमाणाद्धि किंवा मानाधीना मेय सिद्धि इति नियमेन प्रमाणमंतरा पदार्थानां सिद्धि न संभवतीति दार्शनिकाः प्रमेय सिद्धये स्वस्वमतानुसारेण प्रमाणानि अंगीचक्रुः। तत्र न्यायशास्त्रे प्रत्यक्षानुमानोपमान शब्दाः प्रमाणानि इति सूत्रोक्तानि चत्वारि एव प्रमाणानि अंगीकृतानि। एतेषाम् अन्यत्र अंतर्भावाभावात् अन्येषां प्रमाणानां च अत्रैव अंतर्भावात् चतुर्विधम् एव प्रमाणम् अत्र अंगीक्रियते। तत्र प्रत्यक्षस्य प्रामाण्यं सर्वैः दार्शनिकैः अंगीकृतम्, किन्तु न्यायशास्त्रे अनुमानस्यैव प्राधान्यं विद्यते। यतोहि प्रत्यक्षस्यापि प्रामाण्यम् अनुमानाधीनमेव। अतएव प्रत्यक्ष परिकरितमप्यर्थम् अनुमानेन बुभुत्सन्ते तर्करसिकाः। यद्यपि चार्वाकातिरिक्तैः सर्वैः दार्शनिकैः अनुमानस्य प्रामाण्यम् अंगीक्रियते, तथापि नैयायिकानाम् अनुमान प्रमाणे विशेषाग्रहः अवलोक्यते। तत्र कारणं विद्यते। यतोहि ईश्वरास्तित्वं भवतु
वेद प्रामाण्यादिकं वा भवतु सर्वमपि अप्रत्यक्ष वस्तु अनुमानाधीनैव। अतएव न्याय शास्त्रीय तत्व चिंतामणि ग्रंथ घटित अनुमान खंडस्थ व्याप्ति पक्षता हेत्वाभास विषयकाः ग्रंथाः पंचलक्षणी चतुर्दश लक्षणी सिद्धांत लक्षणम सामान्य निरुक्ति सत्प्रतिपक्ष गादाधरी सभ्य विचार प्रकरणम प्रभृतयः प्रकरण ग्रंथाः अथ च विविध वाद ग्रंथाश्च अद्यापि न्याय शास्त्राध्ययनाध्यापने सुप्रतिष्ठिताः सन्ति। इत्थं न्याय शास्त्रमिदं नव्य प्राच्य भेदेन द्विविधम्। अस्य शास्त्रस्य धाराद्वयं विद्यते। नव्यन्यायः प्राचीनन्यायश्च। अनयोः धारयोर्मध्ये प्राचीनन्यायः प्रमेय प्रधानः, नव्यन्यायश्च प्रमाण प्रधानः। आचार्य गौतमादारभ्य प्रायः श्रीमदुदयनाचार्य पर्यन्तं नैयायिकैः विरचिताः न्यायसूत्रं, न्यायभाष्यं, न्यायवार्तिकं, न्यायवार्तिक तात्पर्य टीका, न्यायवार्तिक तात्पर्य परिशुद्धि, न्यायमंजरी, न्यायकुसुमांजलि प्रभृतयः ग्रंथाः प्राचीनन्यायत्वेन ज्ञायन्ते प्रमेय पदार्थ प्रधानत्वात्। एवं महामहोपाध्याय गंगेशोपाध्याय विरचित तत्व चिंतामणि तदाधारित नैयायिकैः विरचिताः दीधिति, माथुरी, जागदीशी, गादाधरी प्रभृतयः ग्रंथाः नव्यन्यायत्वेन ज्ञायन्ते प्रमाण पदार्थ प्रधानत्वात्। प्राचीनन्यायस्य नव्यन्यायस्य च भेदः मुख्यतया तयोः भाषायां शैल्यां चाश्रितोऽस्ति। भेदोऽयं तथा विस्पष्टः विशदश्च विद्यते यत् साधारण पाठकोऽपि जानाति यत् अयं नव्यन्यायः अयं च प्राचीनन्यायः इति। नव्यन्यायस्य प्रधान वैशिष्ट्यं संबंधस्य सूक्ष्म परीक्षणं विद्यते। अस्य कृते सः प्रकारता, विशेष्यता, अनुयोगिता, प्रतियोगिता, संसर्गता, विधेयता, अवच्छेदकता, अवच्छेद्यता, निरूपकता, निरूप्यतादि पारिभाषिक शब्दानां प्रचुरं प्रयोगं करोति। इमे शब्दाः वस्तुद्वयस्य मध्ये संबंधस्य सूक्ष्मतम स्वरूपं विवेचयन्ति। विषय प्रतिपादनेऽपि उभयोः धारयोर्मध्ये स्पष्टम् अन्तरं परिलक्ष्यते। प्राचीनन्यायस्य विषय प्रतिपादनं स्थूलम् अस्ति। सः विषयस्यान्तस्थलं नहीं प्रविशति, विषयस्य बाह्य स्वरूपं स्पृष्ट्वा विरमति। नव्यन्यायस्तु विषयस्यान्तस्थलं यावत् प्रविशति। तेन सूक्ष्म विचाराणाम् अभिव्यक्तिः जायते। नव्यन्याय शास्त्रस्य विचार शैली तथा अभिव्यंजना शैली उभेपि गंभीरेन तरंगे तरस्पर्शिन्यौ च स्तः। नव्यन्याय ग्रंथेषु कोटिक्रमेण
विचाराः तत्र प्रदर्श्यन्ते। विशिष्य लक्षण प्रतिपादनावसरे नव्य न्याय ग्रंथाः सुतराम् उपकुर्वन्ति। किन्तु तथापि मनसि जिज्ञासा जायते यत प्रमेय पदार्थ प्रधान प्राचीन न्याय सत्वे प्रमाण पदार्थ प्रधान नव्य न्यायस्याविर्भाव प्रयोजनम किम? वस्तुतः तत्र बीजम किम? किम प्राचीन न्याये कापि न्यूनता आसीद् वा? जिज्ञासायाम् अस्याम् प्रातस्मरणीयैः गुरुचरणैः महामहोपाध्याय आचार्य विश्वनाथ शास्त्री महाशयैः यत् स्फुटं समुपदिष्टं तत् इदानीम् अपि तथैव स्मर्यते। तेषां मते प्राचीन न्याये यादृश पदार्थ प्रकाशक शैली आसीत् तां श्रुत्वैव कृतकृत्यतां भजमानानां शिष्याणां चेतः यावत् पर्यन्तं शङ्काकुलितं नाभूत्, नापि च परकीय शङ्काभिः समाक्रान्तम्। तावत् पर्यन्तं प्राचीन नैयायिक भाषायामेव यानि प्रमाण प्रमेय संशयादीनि षोडश पदार्थ तत्वानि प्रकाशितानि तानि आश्रित्य आत्मस्वरूप निःश्रेयस विषयः चेतसि समारूढ़ो भूत्। स च प्राचीन न्याय पद्धत्यैव चिन्तितः सन् कार्यकारी अपि आसीदेव। एतावन्मात्रेणैव ते विद्वांसः कृतार्थताम् अलभन्त। सारासार विवेकोऽपि जागृतः एतेषु। संसारे स्थिताः अपि ते विद्वांसः शान्तिं मतिं चोपलभमानाः महानन्दे निमग्नाः सर्वेषाम् अस्माकं सामाजिकानां कृते गुरुपदम् अलङ्कुर्वाणाः वैराग्यं शिक्षयन्तश्च कुपथान् निवर्तकाः बभूवुः। अपि च तान् संसार सागरे पतितान् अपि जीवान् संसार सागरात् पारं प्रापयितुं समर्थाः बभूवुः। इति रीत्या ननेहा विक्रमनाशोऽस्ति प्रत्यवायो न विद्यते इत्यादि वचनानि सार्थकानि बभूवुः। इत्थं यावत् पर्यन्तं भारतवर्षे स्थितेषु देशेषु समाजे स्थितिः जागृता अभूत् तावत् पर्यन्तं न मेस्तेनो जनपदे न कदर्यो न मद्यपः नानाहिताग्निर्ना विद्वान् न स्वैरी स्वैरिणी कृतः इत्यादि वर्णितानि तथ्यानि दृश्यतां संप्राप्तानि आसन्। किन्तु एवं विधा स्थितिः तावत् पर्यन्तमेव समाजे स्थिरा भवति यावत् पर्यन्तं सामाजिकानां चेतः शङ्काक्रान्तं न भवति। अतएव न्यायशास्त्रं प्राचीन भाषायाम् आरब्धम् अपि आत्मतत्व स्वरूप प्रस्फोरणे समर्थम अपि अभूत्। यत् पदार्थानां यथार्थ स्वरूप प्रतिपादनार्थं यानि वाक्यानि प्रयुक्तानि भवन्ति तेषां स्वरूपं प्रदर्शयितुं न्यायेन पञ्चावयवाः प्रतिज्ञा हेतु उदाहरणोपनय निगमनाख्याः प्रयुक्ताः। तथा च प्रतिज्ञया निगमनस्य एकरूपताम् उपनयन पक्षधर्मताम्
उदाहरणेन च अन्वय व्यतिरेक व्याप्ति च ज्ञात्वा निर्णीतोऽर्थः अनिर्णयावस्थां न प्राप्नोत्। फलतः अन्यान्यपि शास्त्राणि न्यायशास्त्रस्य पंचावयव सरणिम् अनुकुर्वाणानि स्वकीयं विषयम् अपि तथैव व्याख्यान्ति स्म। इत्थं प्राचीन न्यायशास्त्रं सर्वत्र विद्वत् समाजे सम्मानम् अलभत। किन्तु यदा किल दैव दुर्विलासात् सामाजिकानां चेतः चञ्चलं भवत् दुष्पथमारोहति तदा सत्यपि प्राचीन भाषायाम् आबद्धे न्यायशास्त्रे प्रमेय विद्या संबद्धं धर्मशास्त्रम् आत्मबोधक शास्त्रञ्च पुनः कुपथमारोहति। तदा शान्तिर्मतिश्च विपरीते भवतः इत्यपि निश्चप्रचम्। दशायाम् अस्यां भगवत पूज्य पादादिकृत भाष्य सम्मतम् अर्थं ज्ञात्वापि अहं वैश्वानरो भूत्वा प्राणिनां देहमास्थितः इत्यादि वचन श्रवणानन्तरं जनतायां विपरीत धारणा समभूत्। यथा अहं भगवान् एकः समुद्रिक् सत्यः अन्यत् सर्वं मिथ्या सो एव अहमेव सर्वत्र वैश्वानरो भूत्वा अन्नं पचामि परोपि नास्ति कुतः परस्व ममैव सर्वम् इत्यादि समाकलय्य लुण्ठने परदारापहरणे नापि लज्जा नापि पापमतिः इति रीत्या स्तेन कर्म कदर्य कर्म मद्यपान व्यसनानि स्वैर कर्माणि स्वैरिण्यश्च समृद्धाः दृश्यन्ते। भगवद भक्ति विद्वत संगति मैत्री शमदम गुणाः अगुणतांगताः तथैव अध्यात्म तदतिरिक्त निगूढ़ार्थौ चिंतितुम् असमर्थाः प्राचीन न्याय सिद्धांतं श्रुत्वा अर्थांतरं कल्पयित्वा आशंकन्ते। तद्यथा घटो नास्तीति श्रुत्वा घटस्य अभावः घटो नास्ति इति अवबुध्य नीलघटाभावः अन्यतराभावः उभयाभावः प्रमेयाभावः एते सर्वे अभावा घटाभावाः सन्त्येव। एवञ्च घट संबन्धिनः सर्वे अभावाः घटाभावत्वेन संगृहीताः बभूवुः। एवं सति घटवत्यपि देशे घटाभावस्य प्रतीतिः भवत्येव जगति। इयमेव दुरवस्था अर्थशास्त्र प्रतिपादिते अर्थेपि जागृता भूत्। यथा अस्पृश्य स्पर्शे शुचितार्थं जलम् अवगाहन्ते एवं चेत् उच्छिष्ट स्पर्शानन्तरं कथं न शरीरम् अशुद्धं भवति कथं न जलेन अवगाहनं कुर्वन्ति इत्यादि अनेके कुतर्काः उत्थाप्यन्ते। तत्र कारणं विद्यानां वैपरीत्येन अर्थोल्लासः जागर्ति। एवं विध उदाहरणेन अहिंसादि शमदम विधायकानि वचनानि अपि विपरीतानाम् अर्थानां प्रकाशकानि बभूवुः। एतद्दोष निराकरणार्थं सुचारु लोक यात्रार्थं भुवन धारण क्षमं राजशासनम् अपरत्र च विपरीत धारणा निवर्तकानां विदुषां समस्त शंका निवारण क्षमाणां सम्मेलनम् आवश्यकम् आस्ते। यतो हि तत् सम्मेलनं विपरीत शंका निरसनं यथा भवेत् तथा परिष्कृत भाषया प्रकाश्य
तत्तज्जनानां चेतः यथा शंका निर्मुक्तं भवेत् तथा निगूढ़ं तत्त्वं प्राकाशयत्। तद्दृष्ट्यैव न्यून बारक इतर बारक पर्याप्त्यादयः द्वित्वादि संख्याश्च परिष्कृताः नव्यनैयायिकैः। इत्थम् अननुगत तत्त्वानाम् अनुगत रूपेण विषय प्रकाशन कला यत्र दृश्यते सा नव्य न्याय विद्या। मित्राणि, नव्य न्याय शास्त्रीय भाषागत दुरूहता विषये बहु जिज्ञासा भवति। भाषा कठिना अस्ति। न्यायशास्त्रस्य भाषागत दुरूहता सूक्ष्माति सूक्ष्म तलस्पर्शी विषय प्रतिपादने अत्यंत सहायिका सती शैली शालीनता युक्ता प्रतिपाद्य पदार्थेषु अंतः प्रविश्य तेषां प्रतिपाद्य पदार्थानां सूक्ष्माति सूक्ष्म तलस्पर्श निष्पक्ष परीक्षणं कृत्वा पदार्थानां यथार्थ स्वरूप निरूपणे सफला भवति। प्राचीन न्यायस्य भाषायां सरलायां सत्यामपि शैल्याः प्रायोगिकात् सांकेतिकात् संक्षेपाच्च विषयगत सूक्ष्मता निःसृता न भवति। फलतः पदार्थानां यथार्थ स्वरूपस्य अप्रकाशितत्वात् नैकाः शंकाः कुतर्काश्च उद्भूताः जायन्ते। परिणामतः सामाजिकानाम् अंतःकरणे भ्रांति विस्तारस्य अवसरः प्राप्यते नास्तिकैः। येन समाजे कुमार्गगामिनां संख्या वृद्धि जायते। एतादृशायाम् अवस्थायां श्री मधुदैनाचार्य महामहोपाध्याय गंगेशोपाध्याय प्रभृति नव्य नैयायिकाचार्याः नव्य न्याय शास्त्र माध्यमेन परिष्कार पूर्वकं पदार्थानां यथार्थ स्वरूप निरूपणं विधाय अस्माकं सामाजिकानां पुरतः संस्थाप्य भ्रांत चित्तात् कुमार गाच्च समरक्ष्य सन्मार्गं संददर्शुः। एतत् सर्वम् अपि अवलोक्य विद्वद्भिः प्रमाण बोधिका सूक्ष्म तत्व प्रकाशिका प्राचीनार्थ समन्वय भाष्य कर्त्री नव्य न्याय विद्या शरणागतत्वेन स्वीकृता। नव्य न्यायस्य सर्वस्मिन्नपि शास्त्रे संक्रांतिरस्ति। यथा पयसि सीतायाः समावेशः अतएव वेदान्तादि दर्शनान्तरं भवतु साहित्य व्याकरणादि शास्त्रान्तरं वा भवतु सर्वत्र विवेचना विधौ नव्य न्याय शैली समागच्छति प्रक्रिया समापतति। नूनं नव्य न्यायेन विना कस्मिंश्चिदपि शास्त्रे तल प्रवेशिता नास्ति सुगमा इति विदुषाम् अनुभवः। संदर्भेऽस्मिन् गुरुचरणानां महामहोपाध्याय दातार शास्त्री महाशयानां स्पष्टं मतम् आसीत् यत् न्यायशास्त्राध्ययनं विना न केवलं सांसारिक व्यवहाराणां लोकव्यवहाराणाम् अपितु वेदानां विभिन्न दार्शनिक ग्रंथानां आध्यात्मिक ग्रंथानां श्रीमद् भगवद गीता श्रीमद् भागवत रामायणादीनां सूक्ष्म ज्ञानं दुष्करं प्रतीयते। अतएव न्याय दर्शनमिदं नूनं सर्वविद्यानां प्रकाशकं सर्वधर्माणां आश्रयभूतं सर्वकर्मणां च
उपाय भूतं विद्यते नास्त्यत्र शंका पंका कलंकावकाशः। इत्थं सर्वमपि आलोच्य विश्वगुणादर्श चंपू कर्तृभिः अभाणि मोहमरुणद्धि विमलीकुरुते च बुद्धिं सूते च संस्कृत पद व्यवहार शक्तिं शास्त्रान्तराभ्यसन योग्यतया युनक्ति तर्कश्रमोऽनुकुरुते किमिहोपकारम्। पद्येनानेन न्यायशास्त्राध्ययन प्रयोजनं स्फुटं भवति। वस्तुतः न्यायशास्त्राध्ययनं प्रयोजनं लक्ष्यं वा किमिति जिज्ञासायां विवक्षितार्थ सिद्ध्यनुकूल षोडश प्रमाण प्रमेयादि पदार्थ तत्वानि विषयाः किंवा द्रव्य गुण कर्म प्रभृति सप्त पदार्थ तत्वानि विषयाः विवक्षितार्थ सिद्धिश्च फलम् इति बहुशः अभ्युपगताः। प्रमाण प्रमेयादि षोडश पदार्थानां वस्तुतः प्रमाण प्रमेयोः मध्ये अथवा प्रमाण प्रमेय प्रमातृषु एव अंतर्भाव संभवः। तथापि अस्माकं सामाजिकानां बुद्धि वैशारद्यार्थम् अन्येषां संशयादि पदार्थानामपि स्वरूपं प्रस्तुतवान् सूत्रकारः। कालान्तरे एतेषां षोडश पदार्थानां द्रव्य गुण कर्म सामान्य विशेष समवाया भावाख्येषु सप्त पदार्थेषु अंतर्भावः स्वीकृतः नैयायिकैः। इत्थम् आत्मादि तत्व ज्ञान प्राप्तिः यथा न्यायशास्त्रस्य लक्ष्यं तथैव आत्मादि तत्व ज्ञान प्राप्तिं प्रति सद्धेतु भूतानां शरीरेन्द्रियादीनां प्रमेयाणामपि ज्ञानं साधनभूतं लक्ष्यमेव। किमधिकम् वस्तुतः भौतिक विकासेन सह आध्यात्मिक विकासस्य अवधारणा प्राचीन भारतीय महर्षिणाम् आसीत्। ते जानन्ति स्म यत् दुःख परिणामि सुखं सुख दुःख मोहात्मकं त्रिगुणात्मकं जगत् क्षणभङ्गुरं विद्यते। अस्य किं प्रयोजनं किं लक्ष्यं कः आनन्दः कश्चेतनः मृत्युः कः कोऽहं कुत्रतः समागतोऽहं संसारेऽस्मिन् किं कर्तव्यं किम् अकर्तव्यं संसारेऽस्मिन् किं ग्राह्यं किं हेयं किमुपेक्षणीयं किं कर्तव्यं कथं वा संसारेऽस्मिन् भाव्यम् इत्येतद् विषयिणी जिज्ञासैव न्याय दर्शनस्य प्रसवभूमिः। नूनं तपोबलेन अनुसन्धित्सवो भारतीयाः मनीषिणः सृष्टिरहस्यस्य उद्घाटनं विधाय पुरुषार्थचतुष्टयेन सह मानव जीवन शैलीं क्रमबद्धां कृत्वा यन्निरतिशयानन्द परम पुरुषार्थ भूतं मोक्ष लक्ष्यं कल्पितवान् तत्रेषां परसहस्राधिक वर्षाणाम् अनुसन्धान परिणामोपगन्तव्यः। पश्यन्तु ईशावास्योपनिषदः प्रथमा पंक्तिः ईशावास्यमिदं सर्वं यत् किंच जगत्यां जगत् तेन त्यक्तेन भुञ्जीथाः मा गृधः कस्य सुद्धनम्। अस्तु इत्थं न्यायशास्त्रस्य आत्मायि तत्त्वज्ञानजन्य परमपुरुषार्थभूत मोक्ष एव परमं लक्ष्यं वेद प्रामाण्य प्रतिपादकत्वात् सर्वशास्त्रोपकारकत्वात् सर्वलोकोपकारकत्वात् मोक्ष प्रतिपादकत्वाच्च न्याय दर्शनमिदं सर्वेषु शास्त्रेषु मध्ये मूर्धन्यतमं स्थानं लभते नास्त्यत्र संशयावकाशः। अतः सर्वैः ज्ञानपिपासुभिः नूनमेव न्यायशास्त्राध्ययनं कर्तव्यमेव। न्यायशास्त्राध्ययनेन एव वयं समस्ताः अपि समस्याः निरस्यामः
इति मे दृढ़ विश्वासः। अस्तु एतावत्कालावच्छेदेन न्यायशास्त्रस्य स्वरूपं लक्ष्यं च इति विषयमधिकृत्य यथा निर्दिष्ट उद्देश्यरूपेण चर्चा जाता, मन्ये अग्रे अवसरश्चेत् विषय विशेषमधिकृत्य लक्षण परीक्षण क्रमेण चर्चा भविता। अन्ते अवसरेस्मिन् पुनरेकवारं भवतां भवतीनां च कृते नमो वाक्यं विधाय विरमामि विस्तरात्। जयतु भारतं, जयतु संस्कृतं, वन्दे संस्कृतमातरं। धन्यवादाः।